तण्डूलां गृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं दिगातु भेषजं सन्नो वस्तुत्रिपदे संगतुस्तवे विश्वानिदेव सवितर्दुरितानि पराशुभ जलभद्रं दन्नहाशुभ रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीतायापतये नमः। रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनं च प्रणमामि पुनः पुनः। नमो रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमो रुद्रेन्द्रयमान्येभ्यो नमो चन्द्रार्कमरुद्गणेभ्यः सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्।